ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु शैक्षिकप्रकरणे स्मः। अस्य शैक्षिकप्रकरणस्य अस्माकं क्रमे गतपाठः प्रथमः पाठः प्रवृत्तः। तस्मिन् प्रथमे पाठे तत्र शैक्षिकप्रकरणस्यास्य प्रथमं सूत्रम् अस्माभिः पठितं शेषे इति। शैक्षिक इति शब्दस्य अर्थः दृष्टः। प्रकृते च शेषपदार्थः कः, शेष इत्यनेन किम् अवगन्तव्यं, तच्च अपत्यादिचतुरर्थ्यन्तात् अन्यः यः अर्थः सः शेषः इति अस्माभिः तत्र पठितं। ततश्च तादृशे शेषार्थे अणादयः प्रत्ययाः भवन्ति शेषे इत्यनेन सूत्रेण इति अस्माभिः ज्ञातम्। तर्हि अपत्यार्थादारभ्य चतुर्थीं यावत् के ये अर्थाः पठिताः तान् अर्थान् तेभ्यः अर्थेभ्यः भिन्नाः के अर्थाः भवितुम् अर्हन्ति तेषां कानिचन उदाहरणानि प्रकृते प्रदत्तानि, तानि अस्माभिः पठितानि। तद्यथा चक्षुषा गृह्यते चाक्षुषं रूपं, श्रावणशब्दः, औपनिषदः पुरुषः, दृशति पिष्टाः दार्शदाः सक्तवः, उलूखले क्षुण्णः औलूखलो यावकः, अश्वैरुह्यते आश्वो रथः, चतुर्भिरुह्यते चातुरं शकटं, चतुर्दश्यां दृश्यते चातुर्दशं रक्षः इति एते विशिष्टाः केचन अर्थाः ये इतः पूर्वम् अस्माभिः न पठिताः तेषां विषये अत्र अस्माभिः पठनं कृतं। तत्र च सयुक्त्या अथवा सयुक्ति शेषे इति यत् सूत्रं भवति तत्सूत्रं लक्षणमपि भवति अधिकारोऽपि भवति। अर्थात् तेन विधानमपि क्रियते, विधिसूत्रमपि अस्ति, तद् अधिकारसूत्रमपि भवति इति तत्र अस्माभिः व्याख्यायां विस्तरेण चर्चापूर्वकं ज्ञातं पठितं। ततश्च अस्य अधिकारः क्व यावत् अस्ति, नाम उत्तराधिकारावधिः कः इति चेत् तत्र तस्य विकारः इत्यतः पूर्वम् अर्थात् तृतीयपादस्य चतुर्थाध्यायस्य तृतीयपादस्य 34 सूत्रात् पूर्वं तत्र शेषाधिकारः भवति इति अस्माभिः तत्र पठितं। किञ्च व्याख्यायां विशिष्टाः विचाराः, नाम शेषे इति सूत्रस्य आरम्भस्य प्रयोजनं किमर्थमिदमारभ्यते, शैशिकान् मतुवर्थियान् शैशिको मतुवर्थीयः नेष्टः स्वरूपः नेष्टः इति कृत्वा तस्येदम् इत्यनेन एव प्रकृते निर्वाहो न भवति। शैशिकात् शैशिकः नेष्टः इति कृत्वा तत्र शेषाधिकारः कर्तव्यः। तत्र केचन विशिष्टाः अर्थाः, कानिचन विशिष्टानि च विधानानि पठनीयानि इति इत्यादीनि तत्र विभिन्नानि प्रयोजनानि व्याख्यायाम् अस्माभिः दृष्टानि। किञ्च अस्य सूत्रस्य आरम्भस्य अथवा अस्य प्रकरणस्य आरम्भस्य प्रयोजनम् अस्माभिः अत्र दृष्टं। तत्र इतोपि अग्रे अस्य प्रकरणस्य प्रयोजनम् अथवा शेषे इति अधिकारस्य प्रयोजनं तत्र व्यवहारकाले, अर्थात् यदा अस्माभिः उदाहरणानां सिद्धेः व्यवहारः अथवा सूत्राणाम् अर्थज्ञानस्य व्यवहारः उत्तरोत्तर अस्मिन् क्रमे करिष्यते, तदा सर्वा अपि स्पष्टता अनुपदमेव भविष्यति। समीचीनम्।
तत्र ते अर्थाः अपि क्रमशः अग्रे पठिष्यन्ते एव। भवतु, इदानीं वयं एतावान् विषयः अस्माभिः गतपाठे पठितः। अयं च पाठः, प्रथमः पाठः अस्माकं सम्पन्नः। गतपाठस्य अन्ते व्याख्यायाः च पङ्क्तिः इत्थम् अस्माभिः रक्षिता। प्रपञ्चितं चैतत् तस्यापत्यम् इत्यत्र तस्येदमित्यपत्येपि इत्यादिश्लोकवार्तिकव्याख्यावसरे इति। अस्याः पङ्क्तेः अग्रिमायाः पङ्क्तेः अस्माभिः पठनीयं वर्तते। अग्रिमायाः पङ्क्तेः अग्रे पठनीयं वर्तते, अथवा अग्रिमायाः पङ्क्तेः आरभ्य पठनीयं वर्तते। भवतु, एवञ्च अस्य शैषिकप्रकरणस्य अस्माकं क्रमे द्वितीयः पाठः आरब्धः भवति। तत्र उच्यते सूत्रं साक्षात् शेषे एतस्मात् अनन्तरं विद्यमानं सूत्रं राष्ट्रावारपारात् खखौ इति। सूत्रस्य पदच्छेदः द्रष्टव्यः। राष्ट्रावारपारात् इति पञ्चमी विभक्तेः एकवचनं भवति। खखौ इति प्रथमा विभक्तेः एकवचनं भवति। समीचीनं। तत्र राष्ट्रञ्च अवारपारञ्च राष्ट्रावारपारं समाहारद्वन्द्वः आश्रीयते, तस्मात् राष्ट्रावारपारात् इति। समीचीनं। शेषे इति अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतत् सर्वमपि लभ्यते। समर्थानां प्रथमाद्वा इत्यपि लभ्यते। समीचीनं। व्याख्याता कथयति आभ्यामिति मूले उक्तं। सूत्रार्थं पश्यन्तु। मूले आभ्यां क्रमात् घखौ स्तः इति। काभ्यां? राष्ट्र इति शब्दात् अवारपारशब्दाच्च। अवारपारशब्दस्य च अर्थं वयं जानीयाम इति चिन्तयामि। पूर्वं क्वचित् चर्चा कृता आसीत्। यथा मध्ये तत्र नदी अस्ति इति चिन्तयन्तु। नद्याः अस्मिन् स्थाने वयं स्मः। यस्मिन् स्थाने वयं स्मः तत् स्थानम् अवारम् इत्युच्यते। नद्याः सः भागः यः वर्तते तत् स्थानं पारः इत्युच्यते। पारे मध्ये षष्ठ्या वा इत्यत्र पारे गङ्गम् इत्यादिषु कदाचित् अस्माभिः चर्चितं, मध्येपि क्वचित् आगतमासीत्। एवञ्च समुद्रः अस्ति, तस्य यस्मिन् भागे वयं स्मः सः भागः अवारः। समुद्रात् तस्मिन् भागे, समुद्रात् ततः यः भागः अस्ति श्रीलङ्का इत्यादि, सः भागः पारः इति। तद् लोके अपि गृह्यते, अपि च आध्यात्मिकदृष्ट्या अपि तस्य ग्रहणं क्रियते। अवारः नाम इहलोकः, पारः अर्थात् परलोकः। एतादृशेषु सन्दर्भेषु अपि तत् प्रयुज्यते। विशेषस्तु कोशेषु अपि द्रष्टव्यः अर्थज्ञानाय। भवतु नाम राष्ट्रशब्दस्य च अर्थं वयं जानीमः, प्रसिद्धः शब्दः। तर्हि आभ्यां शब्दाभ्यां क्रमात् अर्थात् यथासङ्ख्यमनुदेशः समानाम् इति परिभाषाबलात् अयमर्थः लभ्यते। क्रमात् घखौ स्तः नाम राष्ट्रशब्दात् घ प्रत्ययः, अवारपारशब्दाच्च ख प्रत्ययः भवति इति। शेषे अर्थात् शेषार्थे गम्यमाने इति। शेषश्च कः इति अस्माभिः पूर्वं दृष्टमेव। अपि च तत्र एकम् अवधानं कर्तव्यं। गतपाठे मूले ग्रन्थे शेषगताः अर्थाः ये ग्रहणाद्यर्थः चक्षुषा गृह्यते, चाक्षुषं रूपं
ये ग्रन्थकारेण परिगणिताः तावन्तः एव इति न, अन्येपि अर्थाः अत्र गृहीतुं शक्यन्ते, ये अपत्यादारभ्य चतुरर्थीं यावत् न पठिताः। अस्तु, ततः व्याख्यातारं पश्यामः किं कथयति अग्रे। राष्ट्रशब्दात् अवारपारशब्दात् च इत्यर्थः। अस्तु, तत्र प्रयोगः साध्यते। राष्ट्रियः इति तत्र उच्यते। राष्ट्रे जातः भवः इत्यादिः अर्थः यथा योग्यं बोध्यः इति। राष्ट्रे जातः अयमर्थः इतः पूर्वं शेषाधिकारात् पूर्वं न पठितः, तत्र जातः, परन्तु अत एव सः शेषाधिकारे निवेशितः। अग्रे वक्ष्यते तत्र जातः इति अर्थविधायकं सूत्रमपि कथयिष्यते, परन्तु सर्वोऽपि शेषः प्रकृते शेषप्रकरणे नोक्तः वर्तते। अतः साक्षात् यः अर्थः नोक्तः वर्तते अत्र तद्भिन्नः अर्थः अपि अस्माभिः प्रयोगान् आश्रित्य प्रकृते स्वीकर्तुं शक्यते, अथवा प्रयोगयोग्यताम् आश्रित्य प्रकृते स्वीकर्तुं शक्यते। एवं खलु। अतः राष्ट्रशब्दात् घप्रत्ययः कथयति व्याख्याता। घस्य इयः केन सूत्रेण आयने यः फटघचगां प्रत्ययादीनां तेन सूत्रेण घ इत्यस्य स्थाने इयादेशो भवति। अतः राष्ट्र इय, राष्ट्र इत्यत्र अकारलोपः, राष्ट्र इय राष्ट्रिय सुप्रत्ययः सस्य ऋत्वे विसर्गे सति राष्ट्रियः इति रूपं सिद्धं भवति। समीचीनम्। द्वितीयः शब्दः कः? अवारपार। तस्मात् ख प्रत्ययः। तत्र कथयति व्याख्याता अवारपारीण इति खस्य ईनादेशः णत्वम्। तत्र तदेव अवारपारयोः जातादिः इति अर्थः, नाम जातः अथवा तत्र भवः। अतः तस्मिन् अर्थे अथवा युक्ते कस्मिंश्चित् शैक्षिके अर्थे अवारपार इत्यस्मात् शब्दात् ख प्रत्ययः, खकारस्य ईनादेशः, आयने ईनीयः फटझखां प्रत्ययादिना, फटझखाम् अस्तु। खस्य ईनादेशे अवारपार ईन अवारपार ईन। अवारपार इत्यत्र रेफोत्तरवर्तीयः नाम द्वितीयः यः रेफः, तस्मात् परतः विद्यमानः यः अकारः तस्य लोपः यस्येति चैत्यनेन। अवारपार ईन अवारपारीण अट्कुप्वाङ्नुम् इत्यनेन अणत्वम्। अवारपारीण सुप्रत्ययः सस्य ऋत्वे विसर्गे सति अवारपारीणः इति रूपं भवति सिद्धम्। तत्र वार्तिकं वस्तुतः वार्तिकद्वयं, परन्तु वार्तिकद्वयम् एकेन एव वार्तिकेन अत्र पठितवान् ग्रन्थकारः। किं कथयति तत् पश्यामः। आम्, अवारपाराद् विगृहीतादपि विपरीताच्चेति वक्तव्यम् इति। तत्र वार्तिकस्य पदच्छेदं पश्यन्तु। अवारपारात् पञ्चम्यन्तं, विगृहीतात् पञ्चम्यन्तम्, अपि इति अव्ययं, विपरीतात् इति पञ्चम्यन्तं, च इति अव्ययम् इति अव्ययम्, अर्थात् इति इति अव्ययं वक्तव्यमिति प्रथमान्तम्। अस्तु, तत्र या विभक्तिः श्रूयमाणा वर्तते तत्र तां परिभाषां संस्मृत्य, यथा अवारपारात् पञ्चमी वर्तते, अतः तस्मादित्युत्तरस्य वयं वार्तिकस्य अर्थं कुर्मः अथवा वार्तिकस्य अर्थं द्रष्टुं सिद्धाः भवामः। तत्र कथयति व्याख्याता अवारशब्दात् पारशब्दात् च पृथग्भूतादपि खो वक्तव्यः इत्यर्थः।
नाम वार्तिकस्य अर्धस्य भागस्य अयमर्थः। कियद् वार्तिकं कृतम्? अवारपारात् विगृहीतादपि, विगृहीतस्य अर्थात् पृथग्भूतस्य। सूत्रेण तु अवारपार इति शब्दादेव खप् प्रत्ययः उच्यते, परन्तु वार्तिककारः कथयति अवारपार इति समस्तशब्दात् तु भवतु, परन्तु विगृहीतादपि भवतु। विग्रहः यदा क्रियते तदा अवारशब्दः पृथक् भवति, पारशब्दः पृथक् भवति, अतः अवारशब्दादपि खप् प्रत्ययः भवतु, पारशब्दादपि खप् प्रत्ययः भवतु इति वार्तिकस्य अर्थस्य अर्थः सम्पद्यते। अर्धः भागः वार्तिकस्य कः? विपरीताच्चेति। नाम अवारपार एवं खलु सूत्रे शब्दः पठितः, राष्ट्रावारपारात् खखौ। तर्हि अवारपार इत्यत्र शब्दवैपरीत्यं कर्तव्यमिति। सूत्रे अवारशब्दः परतः पूर्वं वर्तते, पारशब्दः परं वर्तते, परः अस्ति। अतः पारशब्दः पूर्वं कर्तव्यः, अवारशब्दः परः कर्तव्यः। एवं खलु। अतः पारावार् इति शब्दः इति विपरीतात् शब्दादपि तत्र प्रत्ययः भवितुम् अर्हति। सम्यक्। अतः तदेव व्याख्याता कथयति पारावारशब्दादपि इत्यर्थः इति। सम्यक्। आम्, तर्हि रूपाणि दत्तानि, त्रीणि रूपाणि इतोपि तर्हि अत्र वृद्धानि भवन्ति, नाम अधिकानि लभ्यन्ते, वार्तिककारेण वर्धितानि भवन्ति। वस्तुतः वार्तिककारेण तु तत्र अनुशासनदृष्ट्या वर्ध्यन्ते। ते प्रयोगाः तु आदौ एव लोके अथवा वाङ्मये श्रूयते, अतः ततः अनयोः ग्रहणं कृतं तावदेव। अस्तु, ततः अवारीणः। तर्हि अवारशब्दात् खप् प्रत्यये सति ईनादेशे सति णत्वादिकं सर्वं विधाय अवारीणः इति रूपं भवति। नाम अवारे जातः इत्येव अर्थः। जातादिः आदिशब्देन तत्र अन्यः अपि कश्चन अर्थः युक्तियुक्तः शैषिकः गृहीतुं शक्यः। केवलात् पारशब्दात् यदि विधीयते खप् प्रत्ययः तर्हि तत्र पारीणः, पारे जातः इति अर्थः तत्र उच्यते। विपरीतात् यदि कथयामः, पारशब्दम् आदौ प्रयुञ्ज्महे यदि, तर्हि पारावार इत्यस्मात् खप् प्रत्यये सति पारावारीणः इति रूपं सिद्ध्यति। समीचीनम् इति। ततः इति एतद्वार्तिकस्थः विचारः सम्पन्नः। इदानीम् अत्र सैद्धान्तिकः कश्चन विचारः पठनीयः वर्तते। अग्रिमा या पङ्क्तिः अस्ति मूले, इह प्रकृतिविशेषाद् घादयः ट्युट्युलन्ताः प्रत्ययाः उच्यन्ते, तेषां जातादयः अर्थविशेषाः समर्थविभक्तयश्च वक्ष्यन्ते इति या पङ्क्तिः मूले दृश्यमाना वर्तते, तस्याः पङ्क्तेः इदानीम् अस्माभिः अर्थः ज्ञातव्यः वर्तते। अतः तस्याः पङ्क्तेः अर्थज्ञानाय व्याख्याता अथवा अर्थबोधनाय व्याख्याता काञ्चित् अवतरणिकां बध्नन् कथयन् अस्ति अथवा कथयति। एवं खलु। अतः तत्र उच्यते, अग्रे पठामः, ननु राष्ट्रावारपार इत्यारभ्य विभाषापूर्वाह्णापराह्णाभ्याम् इत्यन्तैः सूत्रैः। इदानीं राष्ट्रावारपारात् खखौ इति सूत्रम् अष्टाध्याय्यां वयं क्व पठन्तः स्मः, तस्य संख्या बुद्धौ स्थापनीया। साक्षात् शेषे इति सूत्रानन्तरम् अग्रिमं सूत्रं चतुर्थाध्यायस्य द्वितीयपादस्य 93तमं सूत्रं भवति। कथयति, राष्ट्रावारपार इत्यारभ्य विभाषापूर्वाह्णापराह्णाभ्याम् इत्यन्तैः सूत्रैः। विभाषापूर्वाह्णापराह्णाभ्याम् इति सूत्रं क्व वर्तते इति चेत् चतुर्थाध्यायस्य तृतीयपादस्य 24तमं सूत्रं तद् वर्तते। सम्यक्।
इत्यन्तैः सूत्रैः नाम तावत्पर्यन्तैः सूत्रैः। एवं खलु तत्र राष्ट्रादिशब्देभ्यः प्रकृतिभ्यः नाम तत्र सूत्रेषु प्रकृतयः निर्दिष्टाः वर्तन्ते खलु। यथा सद्यः एव सूत्रं पठितम् अस्माभिः, किं राष्ट्रावारवारात् खखौ, तत्र काभ्यां प्रकृतिभ्यां प्रत्ययेन भाव्यं ते प्रकृति अत्र उक्ते वर्तेते, ताभ्यां च कौ प्रत्ययौ भवेतां तौ प्रत्ययोपि उक्तौ वर्तेते। अतः कथयति इत्यन्तैः सूत्रैः, सूत्रै इत्यत्र ढ्रलोपे पूर्वस्य दीर्घोणः इत्यनेन रोरि इत्यनेन रेफस्य लोपे ततः दीर्घे सति सूत्रै इति श्रूयते। अतः तत्र विसर्गः न श्रूयते इति कृत्वा दोषः अस्ति इति तु न भ्रमितव्यम्। अस्तु, प्रकृतमनुसरामः। इत्यन्तैः सूत्रैः राष्ट्रादिशब्देभ्यः प्रकृतिभ्यः शेषे अर्थे प्रत्ययाः विहिताः। एवं खलु। प्रकृते विभाषापूर्वाह्णपराह्णाभ्याम् इति सूत्रस्य एव सङ्कलने किं प्रयोजनम् अत्र व्याख्यातुः तत्तु उत्तरोत्तरं स्पष्टं भविष्यति। यतः अस्माभिः शेषे इत्यस्य अधिकारः मूले एव पठितः। चतुर्थाध्यायस्य तृतीयपादस्य 34 सूत्रं यावत् शेषे इति अधिकारो भवति। परन्तु एषः किं वदति, विभाषापूर्वाह्णपराह्णाभ्यां नाम तत्रैव तृतीये पादे चतुर्थाध्यायस्य तृतीयं पादं यदि वयं पश्यामः तत्रैव 24 सूत्रं विभाषापूर्वाह्णपराह्णाभ्यां। ततः पूर्वं किं कथयति, शेषे अर्थे प्रत्ययाः विहिताः। किं ततः अग्रे शेषः नास्ति वा इति चेत् ततः अग्रे शेषः अस्ति, तत्र जातः इत्यादयः अर्थाः तत एव अग्रे आरभ्यन्ते। किञ्च प्रावृषष्ठप् इत्यादयः प्रकृतयः अपि तत्र विहिताः वर्तन्ते, ठप् प्रत्ययोपि तत्र विहितः वर्तते। अतः विभाषापूर्वाह्णपराह्णाभ्याम् इति यत् सङ्कलनम् अत्र व्याख्याता कुर्वन्नस्ति तत्र किं स्वारस्यम् इति तु अग्रे एव अस्माकं विषयः स्फुटः भविष्यति। सद्यः अस्य शृणुमः किं कथयन्नस्ति एषः। अस्तु, विभाषापूर्वाह्णपराह्णाभ्याम् इत्यन्तैः सूत्रैः राष्ट्रादिशब्देभ्यः प्रकृतिभ्यः शेषे अर्थे प्रत्ययाः विहिताः। सम्यक् इति पङ्क्तेः स्पष्टता अस्माकम् अस्ति। भवतु नाम अत्र एकः एव संशयः, नाम तस्य विकारः इतः पूर्वं किमर्थम् एतेन परिधिः न परिगण्यमानः वर्तते अत्र अस्यां पङ्क्तौ। विभाषापूर्वाह्णपराह्णाभ्याम् इति सूत्रात् पूर्वमेव राष्ट्रादिशब्देभ्यः प्रकृतिभ्यः शेषे अर्थे प्रत्ययः विहितः इति कुतः उच्यमानः एतेन वर्तते। तस्य च रहस्यं कदाचित् अग्रे स्पष्टं भवेत्। अत्र नोक्तं सद्यः, अतः वयं न तत्र अधिकां चर्चां कुर्मः, अग्रे गच्छामः। अस्तु, अग्रे तस्यापत्यम् इत्यादिवत् अर्थविशेषास्तु न निर्दिश्यन्ते। अतः एव एतेन पङ्क्त्या स्पष्टं भवति प्राक्तनः विचारः। नाम तस्यापत्यम् इत्यादिवत् अर्थविशेषास्तु न निर्दिश्यन्ते, नाम ततः पूर्वम् इत्यर्थः। तर्हि इति भाति यत् तत्र जातः इत्यतः पूर्वं तत्र विभाषापूर्वाह्णपराह्णाभ्याम् इति सूत्रं यावत् केवलाः प्रकृतयः एव उक्ताः वर्तन्ते। सम्यक् एतया पङ्क्त्या स्पष्टता भवति। यतः उदाहरणाय तत्र राष्ट्रावारपाराद् घखौ इत्यतः भवन्तः अग्रे यदि किञ्चित् दृष्टिं प्रसारयन्ति तदा तत्र स्पष्टता भवति। नाम सूत्रेषु यथा ग्रामाद्यखयं मध्यमध्यं पठामि, पश्यामः अर्थाः अपि सन्ति वा न वा, अत्रैव स्पष्टता भविष्यति। कत्र्यादिभ्यो ढकै कुलकुक्षिग्रीवाभ्यश्वास्यलङ्कारेषु नद्यादिभ्यो ढक् दक्षिणापश्चात् पुरुषस्तिक् नैव। सत्यम् अग्रे अपि सूत्रेषु अहं पश्यन्नस्मि यत् क्वापि अर्थविशेषः नोक्तः।
कोपधः दृढकच्छादिभ्यश्च मनुष्यतस्थ्योर्विं चतुर्थाध्यायस्य आरम्भे पश्यन्तु युष्मदस्मदोरन्यतरस्य खञ्च तस्मिन्नणिचुष्माकास्माकौ असाम्प्रतिके द्विपादं समुद्रङ्यै मध्ये मध्ये पठन्नस्मि वर्षाभ्यष्ठक् सायञ्चिरं प्राण्ये प्रगेव्यवेभ्यश्च्युटिलौ तुट् च तत्र ट्युल् इत्यनयोः विधानमस्ति विभाषापूर्वाह्णापराह्णाभ्यां सत्यं तदनन्तरम् अर्थः उच्यते कः तत्र जातः सम्यक् आं तर्हि प्राक्तनी पङ्क्तिः नितान्तं सङ्गच्छते तर्हि तस्य विकारः इति सूत्रं यावत् शेषे इत्यस्य अधिकारः अस्ति परन्तु विभाषापूर्वाह्णः पराह्णाभ्याम् इति कुतः अत्र परिगणितम् इति चेत् तावत्पर्यन्तम् अर्थविशेषाः नोक्ताः वर्तन्ते तावत्पर्यन्तं प्रकृतयः एव उक्ताः वर्तन्ते प्रकृतिभ्यः प्रत्ययविशेषाः उक्ताः वर्तन्ते तावदेव ततः अग्रे तस्य विकारः इत्यतः पूर्वं तत्र जातः इत्यादयः अर्थाः अपि उक्ताः वर्तन्ते इति समीचीनं तदेव पुनः अग्रिमां पङ्क्तिं पश्यन्तु तस्यापत्यम् इत्यादिवद् अर्थविशेषास्तु न निर्दिश्यन्ते क्व विभाषापूर्वाह्णापराह्णाभ्याम् अर्थात् तत्र जातः इत्यतः पूर्वं विभाषापूर्वाह्णापराह्णाभ्याम् इत्यस्य च मया सूत्रसङ्ख्या उक्ता एव अतः भवतां पुरतः अष्टाध्यायी स्यात् अष्टाध्यायीं पश्यन्तः भवन्तः अत्रत्यं व्याख्यानम् अवगन्तुं यत्नं यदि कुर्वन्ति तर्हि पूर्णतया स्पष्टता भवति सम्यक् तर्हि किमुक्तम् अर्थविशेषास्तु न निर्दिश्यन्ते तत्र अग्रे कथयति यत्किञ्चित् विभक्त्यन्तेभ्यः राष्ट्रादिप्रकृतिविशेषेभ्यः घादयः च्युटिलुन्ताः प्रत्ययाः स्युः इति नाम यत्किञ्चित् विभक्त्यन्तेभ्यः नाम तत्र याः विभक्तयः दृश्यमानाः वर्तन्ते एवं खलु तत्र राष्ट्रादिप्रकृतिविशेषेभ्यः नाम याः राष्ट्रादिप्रकृतयः उक्ताः वर्तन्ते यथा प्रकृते राष्ट्र अवारपार इति प्रकृतिद्वयं वर्तते एवं किल घादयः ट्युटुलन्ताः प्रत्ययाः स्युः नाम घादयः नाम राष्ट्रावारपारात् घकौ इति घप्रत्ययात् आरम्भः भवति विभाषापूर्वाह्णापराह्णाभ्याम् इत्यतः पूर्वं यत् सूत्रं पठितं तत्र सायञ्चिरं प्राह्णे प्रगेव्यवेभ्यश्च्युटिलौ तुट् च तावत्पर्यन्तं ट्युट्युलन्ताः इत्युक्तं ट्युः एकः प्रत्ययः ट्युल् च अपरः प्रत्ययः तत्र विधीयते तावत्पर्यन्तं ये प्रत्ययाः उक्ताः ते प्रत्ययाः स्युः काभ्यः प्रकृतिभ्यः राष्ट्रादिप्रकृतिविशेषेभ्यः यत्किञ्चित् विभक्त्यन्तेभ्यः नाम तेभ्यः या कापि विभक्तिः स्यात् अथवा तत्र या विभक्तिः परिगणिता स्यात् तस्याः विभक्तेः इति तत्र कथयति समर्थानां प्रथमाद्वा इत्यनुपस्थित्य प्रथमोच्चारितविभक्तिविशेष अनुपस्थितेः इति नाम एषः कथयति नाम समर्थानां प्रथमाद्वा इत्यस्य तत्र उपस्थितिः न स्यात् इति एवं खलु नाम अर्थविशेषस्य कुतः उपस्थितिः न स्यात् तदुच्यते नाम अर्थविशेषस्य विधायकस्य सूत्रस्य अभावात् यथा तस्यापत्यं तस्य इति तत्र उच्यते सास्य देवता सा इति प्रथमान्तम् उच्यते इति प्रथमं पदं यद् भवति तेन यद्निर्दिष्टं भवति तस्मात् प्रत्ययः भवति इति उच्यते दृष्टं साम तत्र तेन इति अनुवर्तते अथवा तेन दृष्टं साम तृतीयान्तात् वयं प्रत्ययं कुर्मः यथा पूर्वमासीत् तथा अत्र न स्यात् कुतः अर्थविधायकानि सूत्राणि नोक्तानि केवलाः प्रकृतयः निर्दिष्टाः वर्तन्ते ताभ्यश्च प्रत्ययाः उक्ताः वर्तन्ते तावदेव
इति अस्याः पङ्क्तिः नाम अतः समर्थानां प्रथमाद्वा इति उपस्थितं न भवति इति कथयति एषः। नाम एकः विचारः क्रियमाणः वर्तते। एवं किल? तर्हि तदेव तत्र विषयः कः आरब्धः वर्तते, यत्किञ्चित् विभक्त्यन्तेभ्यः राष्ट्रादिप्रकृतिभ्यः राष्ट्रादिविशेषेभ्यः घादयः टिटुलुन्ताः प्रत्ययाः स्युः। नाम एतदन्तात् एव एतद्विभक्त्यन्तादेव एते प्रत्ययाः भवेयुः इति नियमः न स्यात् इति। ततः किञ्च अग्रिमं विषयं कथयति, तत्र जातः इत्यादि उत्तरसूत्रेषु तत्र विभाषा एतत् पठितं खलु सूत्रम् अधुना स्मृतं खलु विभाषा पूर्वाह्नापराह्नाभ्याम् इत्यतः अग्रे एव सूत्रं तत्र दृश्यते, तत्र जातः इत्यादि उत्तरसूत्रेषु ततः अग्रे यानि सूत्राणि वर्तन्ते ततः पूर्वं तस्य विकाराः इत्यतः च पूर्वम् अर्थविशेषाः एव निर्दिष्टाः वर्तन्ते। तत्र विशेषाणां निर्देशः कृतः वर्तते। यथा तस्य विकारः प्रावृषष्ठप् संज्ञायां शरदो विङ् पतः पन्तच् अमावास्या वा अर्थविशेषाः अपि सन्ति, किञ्च केवलप्रकृतिप्रत्ययविधायकानि अपि सन्ति तत्र सूत्राणि। अतः एवकारः यः अस्ति सः तु चिन्त्यः अथवा अग्रे स्पष्टः भविष्यति। नाम ततः इत्यादिसूत्रेषु अर्थविशेषाः एव निर्दिष्टाः। तत्र प्रथमोच्चारितसप्तम्यन्तात् यथा तत्र जातः इत्यत्र तत्र इति सप्तम्यन्तं कुतः? सप्तम्याः अर्थे तत्र त्रल् प्रत्ययः विधीयते, सप्तम्यास्त्रल् अथवा सप्तम्यन्तात् त्रल् विधीयते। एवं खलु? तत्तद्विभक्त्यन्तेभ्यः सर्वेभ्यः साधारणाः अणः एव स्युः इति, अणादयः एव स्युः इति। एवं खलु? तर्हि एतद् व्यवस्थाद्वयं यत् प्राप्यमाणं वर्तते तद्व्यवस्थाद्वयं नापेक्षितम्। एकं यत् पूर्वमुक्तं किं, यत्किञ्चित् विभक्त्यन्तेभ्यः राष्ट्रादिप्रकृतिविशेषेभ्यः घादयः टिटुलुन्ताः प्रत्ययाः भवेयुः इत्येकम्। अपि च यत्र केवलाः अर्थाः एव उक्ताः वर्तन्ते तत्र प्रथमोच्चारितसप्तम्यन्तात् तत्तद्विभक्त्यन्तेभ्यः सर्वेभ्यः अपि साधारणः अणादयः एव स्युः, अपेक्षिताः तु तत्र अन्ये अपि। किञ्च पूर्वं यत्किञ्चित् विभक्त्यन्तेभ्यः नाम यां कामपि विभक्तिम् आश्रित्य तद्विभक्त्यन्तात् घादयः स्युः इति स्यात्। तत्र स्पष्टीकरणं कुर्वन् कथयति किम्, इह प्रकृति इत्यादिना मूले पश्यन्तु। इह प्रकृतिविशेषाद् घादयः टिटुलुन्ताः प्रत्ययाः उच्यन्ते। एवं खलु? नाम तदेव ट्युट्युल् प्रत्ययविधानं यावत् अथवा विभाषापूर्वाह्नापराह्नाभ्याम् इति सूत्रं यावत् प्रकृतयः एव वक्ष्यन्ते, तेभ्यः प्रत्ययविशेषाश्च वक्ष्यन्ते। यथा राष्ट्रावार इत्यत्र अस्माभिः दृष्टमेव। अग्रे कथयति, मूले एव पश्यन्तः भवन्तु, तेषां जातादयः अर्थविशेषाः समर्थविभक्तयश्च वक्ष्यन्ते इति। नाम प्रकृते ये प्रत्ययाः उक्ताः घकारादारभ्य घ प्रत्ययादारभ्य टिल् प्रत्ययं यावत् ते तु याभ्यः प्रकृतिभ्यः विहिताः ताः प्रकृतयः एव केवलाः अत्र उक्ताः वर्तन्ते। ततः पूर्वं ततः अग्रे एतेषां नाम अथवा तेषां नाम तत्र येभ्यः प्रकृतिभूतेभ्यः शब्देभ्यः प्रत्ययाः उक्ताः वर्तन्ते तेषां जातादयः अर्थाः समर्थविभक्तयश्च वक्ष्यन्ते इति। एवं खलु? नाम
तत्र जातः इत्यादयः अर्थाः समर्थविभक्तयश्च, नाम का विभक्तिः तत्र अपेक्षिता, का विभक्तिः तत्र युक्तिं भजते, अथवा तत्र या कापि विभक्तिः तत्र भवतु इति यः अनियमः प्रसक्तः, तत्र विभक्तिनिर्णयः अपि अग्रे वक्ष्यते। इति मूले। इदानीम् अस्य समाधानस्य व्याख्यात्रा कथं व्याख्यानं कुर्वन्नस्ति तत् पश्यामः। कथयति, राष्ट्रावार इत्यादिसूत्राणां प्रकृतिविशेषेभ्यः केवलप्रत्ययविधीनाम् अर्थविशेषविभक्तिविशेषाकाङ्क्षायां, नाम सत्यं शेषार्थः, परन्तु शेषे अपि कः अर्थः ग्राह्यः विशेषेण इति चेत् तत्र अत एव राष्ट्रे जातादिः इति अर्थः खलु कृतः। कुतः सः अर्थः कृतः? यतः सः अर्थः अग्रे उक्तः वक्ष्यते, शेषाधिकारे वक्ष्यते। अतः पुनः पश्यन्तु, राष्ट्रावार इत्यादिसूत्राणां प्रकृतिविशेषेभ्यः केवलप्रत्ययविधीनाम् अर्थविशेषविभक्तिविशेषाकाङ्क्षायां तेषां कः अर्थविशेषः स्यात्, का च तत्र कः च तत्र विभक्तिविशेषः ग्राह्यः इति आकाङ्क्षायां तत्र जातः इत्यादि उत्तरसूत्राणां च आकाङ्क्षायाम् अग्रे कथयति, इतः द्वितीयः विषयः, तत्र जातः इत्यादि सूत्राणां च केवलम् अर्थविशेषनिर्देशपराणां समर्थानां प्रथमाद्वा इति विशेषाणां विधेयप्रत्ययविशेषाकाङ्क्षायां परस्परम् एकवाक्यत्वे सति तत्र जातः इत्यादिषु अर्थेषु प्रथमोच्चारित तत्तद्विभक्त्यन्तेभ्यः राष्ट्रादिशब्देभ्यः घादयः ट्युट्युलन्ताः प्रत्ययाः स्युः इति लभ्यते इति भावः। सम्यक्। अस्य अहम् भावं कथयामि। यद्यपि भवद्भिः पठितं श्रुतं सर्वम्। अर्थात् अर्थाः अग्रे वक्ष्यन्ते, प्रकृतयः अपि अग्रे वक्ष्यन्ते। यथा प्रावृषष्ठप् इति साक्षात् तत्र जातः इत्यस्मात् अग्रे एव वर्तते खलु। परन्तु प्रकृते नाम राष्ट्रावाराद्घकौ इत्यतः आरभ्य ट्युट्युल् प्रत्ययविधायकं सूत्रं यावत्, अथवा विभाषापूर्वाणापराणाभ्याम् इति यावत् केवलाः प्रकृतयः निर्दिष्टाः, ताभ्यः प्रत्ययः निर्दिष्टः। तत्र जातः इत्यादयः ये अर्थाः अग्रे वक्ष्यन्ते, अर्थविधायकानि यानि सूत्राणि वक्ष्यन्ते, तैः अर्थविधायकैः सूत्रैः तत्र एतेषां सूत्राणाम् एकवाक्यता करणीया। यथा अहं वदामि, उदाहरणाय एकं निदर्शनं ददामि, अत्र व्याख्यात्रा यदुक्तं विशिष्टैः शब्दैः तत्सर्वम् अवगतं भविष्यति। यथा तत्र जातः इत्यस्ति खलु, तदत्र आनीय योजनीयं। तत्र जातः राष्ट्रावारपाराद्घखौ, नाम कः अर्थः तर्हि भविष्यति? तत्र जातः इत्यस्मिन् अर्थे राष्ट्रशब्दात् अवारपारशब्दात् तत्र खप्रत्ययः, राष्ट्रशब्दात् घप्रत्ययः, अवारपारशब्दात् च खप्रत्ययः भवति इति अर्थः अस्माभिः तत्र लब्धः भविष्यति। अतः वयम् अत्र विग्रहं कुर्मः, राष्ट्रात् जातः इति विग्रहं न करिष्यामः। नाम सद्यः अस्मिन् सूत्रे प्रथमं यत् पदं पठितं वर्तते, तत्र या विभक्तिः वर्तते, तां विभक्तिमाश्रित्य प्रकृते विग्रहं कुर्मः इति न। अतः एव भवन्तः अवधानं कुर्युः, राष्ट्रीयः इति यदा रूपम् अस्माभिः साधितं, तत्र विग्रहः कथं कृतः? राष्ट्रे जातः। किमर्थं तत्र पञ्चमी न स्वीकृता?
इति चेत् अर्थविधायकं यत् सूत्रं वर्तते तत्र जातः तत्र सप्तमी वर्तते। तत्र इत्यनेन सप्तम्यन्तकद्योतकेन अव्ययेन सप्तम्याः बोधः भवति। अतः राष्ट्रे जातः इति अर्थः अस्माभिः स्वीकृतः। कदाचित् अग्रे उच्येत तत्र भवः, तर्हि तत्रापि सप्तमी एव वक्ष्यते। एवं किल? कदाचित् अग्रे वक्ष्यते ततः आगतः, ततः इति पञ्चम्यन्तद्योतकः, तदा वक्तुं शक्नुमः राष्ट्रात् आगतः। कदाचित् अग्रे भविष्यति तेन प्रोक्तं, राष्ट्रेण प्रोक्तम् इति वा तत्र विग्रहः अस्माभिः कर्तुं शक्यते। एवं खलु? अतः प्रकृते नाम आशयः एषः, मूले अवधानं कुर्वन्तु इदानीम्। इह प्रकृतिविशेषात् घादेष्टुटिलन्तः प्रत्ययाः वक्ष्यन्ते, तेषां जातादयः अर्थविशेषाः समर्थविभक्तयश्च वक्ष्यन्ते। अर्थविधायकानि यानि सूत्राणि सन्ति, तत्र जातः, तेन प्रोक्तं, तत आगतः, तेभ्यः अर्थविशेषाः वक्ष्यन्ते। तेषु च अर्थविधायकेषु सूत्रेषु यत् प्रथमान्तं तेन ये निर्दिष्टाः शब्दाः, क्षन्तव्य प्रथमान्तं न, यत् प्रथमं पदम्, एवं खलु? तेन निर्दिष्टा या विभक्तिः तद्विभक्त्यन्तात् प्रत्ययः भविष्यति। अत्र तु केवलं ते शब्दाः अस्माभिः ग्राह्याः। अर्थात् तत्र जातः राष्ट्रावारपारात्खकौ इत्यस्य एकवाक्यतया, तत्र जातः इत्यस्मिन् अर्थे राष्ट्र इति शब्दात् अवारपार इति शब्दात् च घप्रत्ययः खप्रत्ययश्च भवति। तर्हि तत्र नाम तत्र अर्थविधायकं सूत्रं प्रकृते स्वीकृत्य ततः परं समर्थानां प्रथमाद्वा इत्यस्य उपस्थितिः भविष्यति। अन्यथा राष्ट्रावारपाराद्घकौ एतावती एव उक्ते सति समर्थानां प्रथमाद्वा इत्यस्य उपस्थितिर्न जायते। तत्र सामर्थ्यम् अपेक्षितं, सर्वविधं सामर्थ्यं। यत् तत्र उक्तं किं समर्थः पदविधिः इति सामर्थ्यमपि अपेक्षितं, परिनिष्ठितत्वं कृतसन्धिः कार्यत्वमपि अपेक्षितं, वा न वा? अतः सर्वविधसामर्थ्ये एव तत्र प्रवर्तितव्यम्। अर्थः यदि नास्ति, राष्ट्रशब्दात् घप्रत्ययः केवलः उच्यते, अर्थस्तु न ज्ञातः, तर्हि तत्र सामर्थ्यं नास्ति। अतः एव सामर्थ्यानयनाय तत्र अर्थविधायकं सूत्रमपि अपेक्षितम्। समीचीनम् इति कश्चन विशेषः। अपि च पूर्वं चक्षुषा गृह्यते चाक्षुषं रूपं ग्रहणाद्यर्थः यः स्वीकृतः, तस्यापि अस्ति नियमनं। नाम तत्र किमपि सूत्रं नास्ति इति भवद्भिः उच्यते इति चेत् साक्षात् यदि सूत्रम् अग्रे न लभ्येत तेन गृहीतम् इत्यस्मिन् अर्थे, तर्हि तस्येदम् इत्यादिषु तस्य अन्तर्भावः कर्तव्यः। अथवा यदि तस्येदम् इत्यत्र अन्तर्भावे काचित् आपत्तिः, यथा पूर्वमस्माभिः पठिता, तादृशी यदि आपत्तिः वर्तते, तर्हि तत्र शैषिकः कश्चन युक्तियुक्तः अर्थः, यथा तत्र जातः तत्र भवः इत्यादिः, तद्वत् कश्चन युक्तियुक्तः अर्थः तत्र अस्माभिः प्रसङ्गानुरोधेन कल्पनीयः। एवं खलु? अतः यथा चक्षुषा गृह्यते इति उक्तमेव खलु, अर्थः तत्र उक्तः एव खलु। अतः तत्र तृतीयान्तादेव तत्र अणप्रत्ययः भवति, शैषिकः औत्सर्गिकश्च। अतः एतद् नाम वयं किमग्रे पठन्तः स्मः, कथं तत्र शास्त्रस्य प्रवृत्तिः अथवा कः सिद्धान्तः अस्ति, सः आदौ एव अत्र दृढतया स्फुटीकर्तव्यः, सम्यक्तया चिन्तनं विधाय। अन्यथा पश्चात् तर्हि तद् भ्रमाय भवति विषयः। भवतु नाम व्याख्यातुः अयमेव अभिप्रायः यत्तेन उक्तं। तत् पुनः अपेक्षितं चेत् एकवारं पठितुं शक्नुवन्ति। पश्यन्तु, राष्ट्रावार इत्यादि सूत्राणां प्रकृतिविशेषेभ्यः केवलप्रत्ययविधीनाम् अर्थविशेषविभक्तिविशेषाकाङ्क्षायां, नाम कः अर्थः भवतु, अर्थविशेषविभक्तिविशेषः कः अर्थः भवतु, तत्र कस्याश्च किमन्तायाः विभक्तेश्च तत्र
प्रत्ययः भवतु इति एतादृश आकाङ्क्षायां जातायां तत्र जातः इत्यादि उत्तरसूत्राणां च केवलम् अर्थविशेषनिर्देशपराणां समर्थानाम् इति नाम समर्थानां प्रथमाद्वा इति सूत्रलब्धः तत्तद्विभक्तिप्रकृतिविशेषाणां नाम अर्थविधायकस्य सूत्रस्य उपस्थितेः परं तत्र सामर्थ्यं लभ्यते, अतः समर्थानां प्रथमाद्वा इति तदा तत्र उपस्थितं भवति इत्यर्थः। कथयति विशेषप्रत्ययविशेषाकाङ्क्षायां ततः तत्र विशिष्टः प्रत्ययः विशिष्टायां च आकाङ्क्षायां नाम अर्थविशेषस्य तत्र विवक्षायां अथवा आकाङ्क्षायां नाम तत्र अपेक्षायां परस्परम् एकवाक्यत्वे सति एकवाक्यता च कथं कर्तव्या तद् मया सरलतया बोधितमेव। तत्र जातः इति आनीय प्रकृते राष्ट्रावारपाराद्घौ इत्यनेन सह योजनीयं, योजयित्वा तत्र अर्थनिर्णयः तर्हि कर्तव्यः। न केवलं सः एव अर्थः, अन्येपि अर्थाः तत्र ग्राह्याः। तत्र अग्रे कथयति राष्ट्रादिशब्देभ्यः घादयः टिटुलन्ताः प्रत्ययाः स्युः इति लभ्यते इति भावः। अग्रे राष्ट्राद्यन्याभ्यस्तु प्रकृतिभ्यः जाताद्यर्थेषु अणादयः साधारणाः भवन्ति इति। नाम तत्र जातः इत्यत्र अन्या काचित् प्रकृतिः न भवितुमर्हति, परन्तु सा प्रकृतिः अस्माभिः तत्र द्रष्टव्या। सा प्रकृतिः एषु सूत्रेषु न परिगणिता, अग्रे च न यदि परिगणिता, तर्हि तस्याः प्रकृतेः अस्माभिः औत्सर्गिकः अणेव विधातव्यः इति। यत्र केवल अर्थस्य एव विवक्षा वर्तते, प्रकृतेः साक्षात् सूत्रमाध्यमेन यत्र परिचयः नास्ति इत्यर्थः। समीचीनम् इति कश्चन विशिष्टः सिद्धान्तः अत्र स्पष्टतया ग्रन्थकारेण उक्तः, यश्च अस्माभिः बुद्धौ अत्र स्थापनीयः, एतत् संस्थाप्य अग्रे प्रवर्तनीयम्। कदाचित् एतावत् श्रुत्वा स्युः केचन संशयाः, ते गच्छता कालेन भवतां स्पष्टतां यास्यन्ति। एतावता सद्यः सम्बन्धः अग्रे वक्ष्यमाणेषु अर्थेषु प्रकृते उपस्थितासु प्रकृतिप्रत्ययेषु च सम्बन्धः कः, कथम् एकवाक्यता कर्तव्या इति एतावान् विषयः यदि स्पष्टः तर्हि पर्याप्तं, सद्यः भवतु इति एतावदुक्त्वा ततः अग्रे अग्रिमस्य सूत्रस्य अस्ति आरम्भः क्रियमाणः। तच्च भवति सूत्रम् एवं ग्रामाद्यखयम् इति तत्र उच्यते। पदच्छेदमादौ पश्यामः। ग्रामात् पञ्चमी विभक्तेः एकवचनं भवति, यखयम् इति प्रथमाविभक्तेः द्विवचनान्तं भवति, यश्च खञ्च यखयम् इतरेतरयोगद्वन्द्वः तत्र भवति। शेषे इत्यनुवर्तते, तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च, समर्थानां प्रथमाद्वा इति सर्वमपि अनुवर्तते। समर्थानां प्रथमाद्वा तदेव अर्थविशेषविधायकसूत्रस्य एकवाक्यतया अत्र अनुवर्तते इत्यर्थः। अनुवृत्तिः तस्य सर्वत्र अस्ति, अनुवृत्तिः नास्ति इति नास्ति। अस्तु, अनुवृत्तिः नाम अधिकारः इत्यर्थः भवतु। व्याख्याता किं कथयति? उदाहरणे प्रविशति। मूलेऽपि सूत्रार्थः नोक्तः, सूत्रार्थः च स्पष्टः एव। नाम ग्रामशब्दात् शेषार्थे विवक्षिते यप्रत्ययः खञ् प्रत्ययः च भवति इति। उभयोः ग्रामशब्दात् विधानं कृतम् एकस्मिन्नेव सूत्रे इति कृत्वा उभयोः प्रत्ययोः मध्ये बाध्यबाधकभावः नास्ति, न भवति। अस्तु, ग्राम्यः इति तत्र उच्यते व्याख्यात्रा यप्रत्यये यस्येति चेति लोपः।
ग्रामे जातादिः इति अर्थः अत्र ग्राह्यः। सम्यक्। अतः ग्रामशब्दात् यप्रत्ययः यप्रत्ययः यकारादिः खलु। अतः यचिभम् इत्यनेन भसंज्ञा भवति। ग्राम इ ग्राम य ग्राम्य सुप्रत्ययः सस्य ऋत्वविसर्गे सति ग्राम्यः इति सिद्ध्यति। द्वितीयः प्रयोगः उक्तः तत्र ग्रामीणः। ग्रामशब्दात् खञ् प्रत्ययः पर्जन्यवल्लक्षणप्रवृत्त्या आदिवृद्धिः। यतः खञ् इति ञित् अस्ति। समीचीनं। ग्राम ईन भत्वात् अलोपः ग्राम ईन् ग्रामीण अणत्वम् अट्कुपमाङ् इत्यनेन ग्रामीण सुप्रत्ययः सस्य ऋत्वविसर्गे सति ग्रामीणः इति रूपं सिद्ध्यति। इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। अग्रिमं सूत्रं प्रविशामः। अग्रे सूत्रं वर्तते कत्र्यादिभ्यो ढकञ् इति। तत्र पदच्छेदः कत्र्यादिभ्यः इति तत्र पञ्चमी विभक्तेः एकवचनं भवति। ततश्च ढकञ् इति प्रथमा विभक्तेः एकवचनं भवति। तत्र विग्रहः उच्यते। विग्रहः एवं कत्रिः आदिः येषां कत्रि कः शब्दः कत्रि इकारान्तः येषां ते कत्र्यादयः। सम्यक्। प्रकृते शेषे तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इति सर्वमपि अनुवर्तते। सूत्रार्थः तु स्पष्टः एव अस्ति। कत्र्यादिभ्यः ढकञ् प्रत्ययः भवति शेषार्थे। परन्तु कत्र्यादिगणे के शब्दाः पठिताः ते शब्दाः अस्मत्परम्परानुसारेण सकृत् पठ्यन्ते। कत्रि उम्भि पुष्कर पुष्कल मोदन कुम्भी कुण्डिन नगरी महिष्मती वर्मती उख्या ग्राम एते शब्दाः सन्ति। कुड्याया यलोपश्च इति गणसूत्रमपि तत्र वर्तते। समीचीनं। किं कथयति व्याख्याता? उदाहरणे प्रविशति कत्रय इति। तत्र मूले उदाहरणं दत्तं कुत्सितास्त्रयः कत्रयः। तत्र जातादिः कात्रेयकः इति। आदौ कत्रयः इति रूपं साधनीयं। तद्रूपं पूर्वं साधितमस्ति अस्माभिः समासान्तेषु वा समासेषु क्वचित् प्रकरणे साधितमस्ति। कोः कत्तत्पुरुषेचि तत्र वार्तिकमेकं पठितमासीत्। त्रौ च नाम त्रिशब्दे परतः अपि कु इत्यस्य शब्दस्य स्थाने कदादेशो भवति इति पठितमासीत्। तदेव व्याख्याता अत्र स्मारयन् अस्ति। पश्यन्तु। कुत्सितास्त्रयः इति विग्रहः उच्यते। तत्र कुगतिप्रादयः इत्यनेन समासः एवं खलु। अतः कुत्सितार्थे तत्र कु इति उपयुज्यते शब्दः। कु त्रिजस् इति अलौकिकविग्रहः। सुब्लुकि कु त्रि इति शब्दः लभ्यते। तत्र कोः कत्तत्पुरुषेचि इति सूत्रे वार्तिकं पठ्यते त्रौ च। अतः अर्थात् त्रिशब्दे परतः कोः कदादेशः भवति नाम कुशब्दस्य स्थाने कदादेशो भवति इत्यर्थः। अतः कुस्थाने कत् ततश्च कत्रि इति मूलशब्दः सिद्धः भवति। बहुवचनान्ततात्र वर्तते एव इति कृत्वा कत्रयः इति प्रथमाविभक्ते बहुवचने भवति। सम्यक्। तर्हि कुत्सिताः त्रयः देशविशेषः अपि भवितुम् अर्हन्ति स्थानविशेषः अपि भवितुम् अर्हन्ति।
ग्रामविशेषाः अपि भवितुम् अर्हन्ति, जनविशेषाः अपि भवितुम् अर्हन्ति। तत्र जातादिः। अतः शेषार्थः तत्र जातः भवः आगतः इति किमपि एतादृशे अर्थे तत्र जातः इत्यस्मिन् अर्थे तत्र ढकञ् प्रत्ययः। अतः कथं विग्रहः इति चेत् तदेव आमां कुत्सिताः त्रयः इति खलु उक्तं। कत्रौ जातादिः इति विग्रहः कर्तव्यः। यथा मूलशब्दः कः? कत्रि इति। कत्रि ङि इत्यस्मात् सप्तम्यन्तात् ढकञ् प्रत्ययः जाताद्यर्थे। कत्रि तत्र लुकः परं कत्रि ढकञ् इति अवस्थायां कथयति व्याख्याता ढकारस्य ए आदेशः। एवं खलु? आदिवृद्धिश्च कात्रि एय कात्रि एय एवं खलु? कात्रि एय का ढकञ् अस्ति खलु? तर्हि का स्थितिः जाता अत्र किञ्चित् अवधानेन। कात्रि एय क ढकञः कञ् अपि खलु अवशिष्टः। कात्रि एय क अग्रे व्याख्याता कथयति लोपो व्योर्वल् इत्यनेन लोपः। कथं लोपः उच्यते? यतः एतेन सूत्रेण कः प्रत्ययः उच्यते? ढकञ् प्रत्ययः उच्यते। आयनेयीनीयः इत्यनेन तु केवलस्य ढस्य एव खलु तत्र ए आदेशः क्रियते। अतः कात्रि एय् अक एवं खलु? कातृ एय अक यकारात् परतः तत्र वल्लेव नास्ति। तर्हि लोपो व्योर्वलि इत्यनेन कथं लोपः? वा न वा? कातृ एयक इति खलु सिद्धं वर्तते। एय् इति आदेशः कृतः, स च ढ इत्यस्य एव स्थाने जातः वर्तते। तर्हि कात्रेय अक इति सम्पन्नं वर्तते। कात्रेय अक नाम कात्रेय अक इति सम्पन्नं वर्तते। वा न वा? यथा तत्र स्त्रीभ्यो ढक् इति विनताशब्दात् ढक् प्रत्ययः खलु क्रियते। तर्हि ए आदेशः कस्य स्थाने भवति? ए आदेशः केवलस्य ढस्य स्थाने एव भवति। ढकारोत्तरवर्ती अकारः तु अवशिष्यते खलु। अतः तत्र तत्र वैनतेय इति अन्ते अकारान्तता तस्य श्रूयते। तद्वत् प्रकृते यद्यपि ढक् प्रत्ययः नास्ति, प्रकृते ढकञ् इति प्रत्ययः वर्तते। सम्यक्। तर्हि तु कात्रि एय अर्थात् ढकारोत्तरवर्ती अकारः अवशिष्येत। ए आदेशस्तु आयनीयः इत्यनेन केवलस्य ढकारस्य स्थाने एव स्यात्। तथा चेत् परतः वल् न लभ्यते खलु। ककारस्य ढकञः ककारः वल् रूपः सः न लभ्यते, अकारः परतः लभ्यते। एवं खलु? तर्हि लोपो व्योर्वलि इति न प्रवर्तेत। तर्हि कस्य प्रवृत्तिः स्यात्? तर्हि प्रकृते प्रकारान्तरेण व्याख्यानं कर्तव्यं। यतः प्रयोगः तु कात्रेयकः इत्येव लक्ष्यते। प्रकृते अतो गुणे इत्यनेन पररूपं कर्तव्यं। यतः अदन्तात् परतः गुणवर्णः वर्तते। अत्र च विद्यमानः यः अकारः सः पदस्य अन्ते नास्ति। अतः ततः परतः विद्यमानः यः अकारः तत्र सः गुणवर्णः वर्तते। गुणादेव च परतः वर्तते। अतः अतो गुणे इत्यनेन तत्र गुणे सति कात्रेय अनयोः गुणः जातः। कात्रेयक सुप्रत्ययः सस्य ऋत्वविसर्गे सति कात्रेयकः इति रूपं साधनीयं। वा न वा? लोपो व्योर्वलि इति तु यद्व्याख्यात्र उच्यमानं वर्तते तथा यदि उच्येत तर्हि
तत्र ढकारोत्तरवर्ती अकारः उच्चारणार्थः स्वीकर्तव्यः। तर्हि केवलः तत्र ढ इति व्यञ्जनं केवलं व्यञ्जनमेव अस्ति इत्येव चिन्तनीयं। तस्य स्थाने एय इति यकारान्तः आदेशः। तथा चेत् क्लेशः नास्ति। कात्रे य क परन्तु लोपो व्योर्वलि तु तथापि न खलु सङ्गच्छते। भ्रान्तः अहमेव वा व्याख्याता वा न वा? यतोहि लोपो व्योर्वलि इत्यनेन यदि यकारलोपः एव कृतः भोः, तर्हि कात्रेयकः इत्यत्र यकारश्रवणमेव न भवति। अतः नितान्तम् अत्र दोषः अस्ति, व्याख्यातुर्दोषः। अतः एषा पङ्क्तिः परिष्करणीया। यलोपविषयस्तु कथञ्चिदपि न युज्यते, अन्यथा कथं वा तत्र कात्रेयकः इति रूपे यकारश्रवणं स्यात् भोः? सम्यक्। अतः तदेव नास्ति अत्र ढकारोत्तरवर्ती अकारः उच्चारणार्थः, सः तत्र अस्ति एव। अत्र पररूपमेव आश्रयणीयम्। अतो गुणे इत्यनेन पररूपे सति कात्रेयकः इति रूपं तत्र साधनीयम्। अतः अयं कश्चन दोषो भाति अत्र। समीचीनम्। अतः कात्रेयकः इति रूपं यकारे सत्येव लभ्यते, अन्यथा कथं वा न वा? भवन्तः अपि चिन्तयन्तु। यकारलोपः यदि कृतः तर्हि तु कात्रेकः इति अनिष्टः प्रयोगः स्यात्। अतः अयं दोषः अत्र परिष्कर्तव्यः। पादटिप्पण्यामपि सम्पादकेन न किमपि उक्तम्। समीचीनम्। अतः अत्र अवधानं कुर्वन्तु। भवतु नाम। एवञ्च अद्यतनपाठस्य अत्रैव उपसंहरणं क्रियते। श्वः अग्रिमं रूपं वयं साधयिष्यामः, अग्रे च पठिष्यामः। अत्रैव मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च शैशिकप्रकरणस्यास्य अस्माकं क्रमे द्वितीयः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।